मित्राणि नमस्कारः। अधुना वयं सप्तमपाठस्य चतुर्थं भागं पठामः। अस्मिन् भागे वयं लङ्लकारस्य क्रियापदानाम् अभ्यासं करिष्यामः। अत्र द्वयोः बालिकयोः सम्भाषणं प्रदत्तम् अस्ति। एतस्मिन् सम्भाषणे क्रियापदानि रेखाङ्कितानि कृतानि सन्ति। एतेषु क्रियापदेषु कः उपसर्गः, कः धातुः, कः लकारः, कः पुरुषः, किञ्च वचनम् अस्ति इति एकैकस्य विवेचनं क्रमशः लिखन्तु। सम्भाषणम् एवम् अस्ति। ह्यः त्वं किमर्थं विद्यालयं नागच्छः? ह्यः अहं मातुलगृहम् अगच्छम्। त्वया सह के अगच्छन्? सर्वे कुटुम्बसदस्याः एव अगच्छन्। किं तत्र विशेषकार्यक्रमः आसीत्? तत्र गृहप्रवेशोत्सवः आसीत्, अतः वयं सर्वे तत्र अगच्छाम। त्वं तत्र किं किम् अकरोः? मम माता यत् आदिशत् तत् अहम् अकरवम्। तव माता भगिनी च किं किम् अकुरुताम्? ते अतिथीन् अभ्यवादयताम्, सर्वान् च मिलित्वा प्रासीदताम्। अधुना एकैकस्य वाक्यस्य विवेचनं कुर्मः। तत्र प्रथमं वाक्यम् अस्ति, ह्यः त्वं किमर्थं विद्यालयं नागच्छः? अत्र क्रियापदं किमस्ति? पश्यन्तु, वाक्ये नागच्छः इति रेखाङ्कितं पदम् अस्ति। नागच्छः इत्यत्र न आगच्छः इति सन्धिच्छेदः भवति। आगच्छः इति क्रियापदं भवति। आगच्छः इत्यत्र आ इति उपसर्गः अस्ति। गम् इति धातुः अस्ति। आगच्छः इति रूपं लङ्लकारे भवति। अत्र मध्यमपुरुषः एकवचनं च भवति। द्वितीयं वाक्यम् एवम् अस्ति, ह्यः अहं मातुलगृहम् अगच्छम्। अत्र अगच्छम् इति क्रियापदम् अस्ति। अस्मिन् क्रियापदे कोऽपि उपसर्गः नास्ति। अत्र गम् इति धातुः अस्ति। लङ्लकारः अस्ति। उत्तमपुरुषः अस्ति। एकवचनं च अस्ति। सम्भाषणस्य तृतीयं वाक्यम् एवम् अस्ति, त्वया सह के अगच्छन्? अस्मिन् वाक्ये अगच्छन् इति क्रियापदम् अस्ति। अत्र कोऽपि उपसर्गः नास्ति। अगच्छन् इति क्रियापदं गम् धातोः लङ्लकारे प्रथमपुरुषस्य बहुवचनस्य रूपं भवति। चतुर्थं वाक्यम् अस्ति, सर्वे कुटुम्बसदस्याः एव अगच्छन्। अत्र अगच्छन् इति क्रियापदम् अस्ति। अत्र कोऽपि उपसर्गः नास्ति। अगच्छन् इति क्रियापदं गम् धातोः लङ्लकारे प्रथमपुरुषस्य बहुवचनस्य रूपं भवति। पञ्चमं वाक्यम् अस्ति, किं तत्र विशेषकार्यक्रमः आसीत्? अत्र आसीत् इति क्रियापदम् अस्ति। अत्र कोऽपि उपसर्गः आरम्भे नास्ति। अस् धातोः लङ्लकारे आसीत् इति रूपं भवति। आसीत् इति रूपं प्रथमपुरुषस्य एकवचनं भवति। तत्र गृहप्रवेशोत्सवः आसीत्, अतः वयं सर्वे तत्र अगच्छाम। अस्मिन् षष्ठे वाक्ये द्वयं क्रियापदम् अस्ति। प्रथमम् आसीत् इति क्रियापदम् अस्ति। द्वितीयम् अगच्छाम इति क्रियापदम् अस्ति। आसीत् इति अस् धातोः लङ्लकारे प्रथमपुरुषस्य एकवचनस्य रूपं भवति इति तु वयं पूर्वमेव ज्ञातवन्तः।
अधुना अगच्छाम इति द्वितीयस्य क्रियापदस्य विषये ज्ञातव्यम् अस्ति। अस्मिन् क्रियापदे कोऽपि उपसर्गः नास्ति। अगच्छाम इति क्रियापदं गम् धातोः लङ्लकारे उत्तमपुरुषस्य बहुवचनस्य रूपं भवति। इदानीं सप्तमं वाक्यं पश्यामः। त्वं तत्र किं किम् अकरोः? अत्र क्रियापदम् अकरोः इति अस्ति। अत्र आरम्भे उपसर्गः नास्ति। कृ धातोः लङ्लकारे मध्यमपुरुषे एकवचने अकरोः इति रूपं भवति। अग्रिमं वाक्यं पश्यन्तु। मम माता यत् यत् आदिशत् तत् तत् अहम् अकरवम्। अस्मिन् वाक्ये आदिशत् इति प्रथमं क्रियापदम् अस्ति। अत्र आ इति उपसर्गः, दिश् इति धातुः, लङ्लकारः प्रथमपुरुषः एकवचनं च अस्ति। वाक्ये द्वितीयं क्रियापदं किमस्ति? आम्, सम्यक्, अकरवम् इति द्वितीयं क्रियापदं भवति। अत्र उपसर्गः नास्ति। कृ धातुः अस्ति, लङ्लकारः अस्ति, उत्तमपुरुषः अस्ति, एकवचनं च अस्ति। अग्रिमं वाक्यं पश्यन्तु। तव माता भगिनी च किं किम् अकुरुताम्? अस्मिन् वाक्ये अकुरुताम् इति क्रियापदम् अस्ति। अत्र आरम्भे उपसर्गः नास्ति। अकुरुताम् इति कृ धातोः लङ्लकारे प्रथमपुरुषे द्विवचनस्य रूपं भवति। एतस्य सम्भाषणस्य अन्तिमं वाक्यं पश्यन्तु। ते अतिथीन् अभ्यवादयताम् सर्वाञ्च मिलित्वा प्रासीदताम्। वाक्ये प्रथमं क्रियापदम् अस्ति अभ्यवादयताम् इति। अस्मिन् क्रियापदे अभि इति उपसर्गः अस्ति। एतत् क्रियापदं वद् धातोः लङ्लकारे प्रथमपुरुषे द्विवचने भवति। वाक्ये द्वितीयं क्रियापदम् अस्ति प्रासीदताम् इति। अस्मिन् क्रियापदे प्र इति उपसर्गः भवति। एतत् पदं सद् धातोः लङ्लकारस्य प्रथमपुरुषस्य द्विवचनं भवति। एवं प्रकारेण लङ्लकारस्य क्रियापदानां निर्माणम् अस्माभिः सामान्यतया ज्ञातम्। अग्रिमे अभ्यासे पुनः क्रियापदानाम् अभ्यासं कुर्मः। एतावता वयं सप्तमपाठस्य चतुर्थं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।